भ्रमराम्बाष्टकम्। चाञ्चल्यारुणलोचनाञ्चितकृपाम् चन्द्रार्कचूडामणिम् चारुस्मेरमुखां चराचरा जगत्संरक्षणीं तत्पदाम् चञ्चम्पकनासिकाग्रविलसन् मुक्तामणिरञ्जिताम् श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कस्तूरीतिलकाञ्चितेन्दुविलसत् प्रोद्भासि फालस्थलीं कर्पूरद्रवमिश्रचूर्णखदिरा मोदोल्लसद्वीटिकाम् लोलापाङ्गतरङ्गितैरधिकृपा सारैर्नतानन्दिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमरालमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटै राजत्पदाम्भोरुहां राजीवायतमन्दमण्डितकुचां राजाधिराजेश्वरीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। षट्टारां गणदीपिकां शिवसतीं षड्वैरिवर्गापहां षट्चक्रान्तरसंस्थितां वरसुधां षड्योगिनी वेष्टितां षट्चक्राञ्चितपादुकाञ्चितपदां षड्भावगां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथादृतपालितत्रिभुवनां श्रीचक्रसञ्चारिणीं ज्ञानसक्तमनोजयौवनलसद् गन्धर्वकन्यादृतां दीनानामातिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिकां लाक्षालसद्रागिणीं सेवायातसमस्तदेववनितां सीमन्तभूषान्वितां भावोल्लासवशीकृतप्रियतमां भण्डासुरच्छेदिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। धन्यां सोमविभावनीयचरितां धाराधरश्यामलां मुन्याराधनमोदिनीं सुमनसां मुक्तिप्रदानव्रतां कन्यापूजनसुप्रसन्नहृदयां काञ्चीलसन्मध्यमां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कर्पूरागरुकुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्टोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां
गम्भीरां गजगामिनीं गिरिसुतां गन्धाक्षतालङ्कृतां गङ्गा गौतमगर्गसन्नुतपदां गां गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्रीभ्रमराम्बाष्टकं सम्पूर्णम्।